ॐ हरिः ॐ ब्रह्मा मुरारी त्रिपुरान्तकारी भानु शशि भूमिसुतो बुधश्वः गुरु शुक्रः शनि राहु केतुभिः सर्वे ग्रहाः शान्तिकरा भवन्तु। ॐ सूर्यः सौर्यमथेन्दरुच्च पदवीं शनि मङ्गलं मङ्गलाशतबुद्धिं च बुधस्य गुरुश्च गुरुतां शुक्रः सुखं शंसनीः। राहुर्बाहुबलं करोति सततं केतुं कुलस्य उन्नतिं नित्यं प्रतिकरा भवन्तु मम ते सर्वे अनुकूला ग्रहाः। ॐ जपाकुशं शङ्कासं कश्यपेयं महादुतिं तमो हरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं दधिशङ्कतुराभारं क्षीणोदानवशम्भवं नमामि शस्निं समं सोमं शम्भोर्मुकुटभूषणम् धरणीगर्भशम्भूतं विद्युत्कान्तिमं समप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणम्यहम् प्रियाङ्गुलिका श्यामं रूपेण प्रतिम्बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणम्यहम् देवानां च ऋषीणां च गुरुकाञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिम् हिमकुन्दमृडालाभं दैत्यानामं परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम् नीलाम्बोष्यमाभासं रविपुत्रं यमाग्रजं छायामार्तसम्भूतं तं नमामि शनैश्चरम् अर्धकायं महावीर्यं चन्द्रादित्यमिमर्दनं सिंहकाकगर्भसम्भूतं तं नाहुं प्रणमाम्यहम् पलाशपुष्पसङ्काशं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम् इति व्यासमुखोदगीतं या पठेत् सुषुमाहिता दिवा वा या दिवा रात्रो विघ्नशान्तिर्भविष्यति नरनारी नृपाणां च भवे दुःख स्वप्ननाशनम् ऐश्वर्यं तुल्यं तेषाम् आरोग्यं पुष्टिवर्धनम्। बोलो श्री नवग्रह मंडल देवताभ्यो नमः।